గోవింద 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 గోవింద. प्रतितिष्ठन्ति तिष्ठन्ति पृष्ठं पृष्ठं वै वै दिवाकीर्त्यं पार्श्वे दिवाकीर्त्यमिति दिवाकीर्त्यं पार्श्वे परः सामानः पार्श्वे इति पार्श्वे परः सामानोभितः परः सामान इति परः सामानः अभितो दिवाकीर्त्यं परः सामानः दिवाकीर्त्यमिति दिवाकीर्त्यं परः सामानो भवन्ति परः सामान इति परः सामानः भवन्ति तस्मात् तस्मादभितः अभितः पृष्ठं पृष्ठं पार्श्वे पार्श्वे भूयिष्ठाः पार्श्वे इति पार्श्वे भूयिष्ठा ग्रहाः ग्रहा गृह्यन्ते गृह्यन्ते भूयिष्ठं भूयिष्ठं शस्यते शस्यते यज्ञस्य यज्ञस्यैव एव तत् तन्मध्यतः मध्यतो ग्रन्थिं ग्रन्थिं ग्रथ्नाति ग्रथ्नात्यविस्रगुंसाय अविस्रगुंसाय सप्त अविस्रगुंसायेत्यविस्रगुंसाय सप्त गृह्यन्ते गृह्यन्ते सप्त सप्त वै वै शीर्षण्याः शीर्षण्याः प्राणाः प्राणाः प्राणान् प्राणा इति प्राणाः प्राणानेव प्राणानिति प्राणान् एव यजमानेषु यजमानेषु दधति दधति यत् यत्पराचीनानि पराचीनानि पृष्ठानि पृष्ठानि भवन्ति भवन्त्यमुम् अमुमेव एव तैः तैर्लोकम् लोकमभ्यारोहन्ति अभ्यारोहन्ति यत् अभ्यारोहन्तीत्यभि आरोहन्ति यदिमम् इमं लोकम् लोकन्न न प्रत्यवरोहेयुः प्रत्यवरोहेयुरुत् प्रत्यवरोहेयुरिति प्रति अवरोहेयुः उद्वा वामाद्येयुः माद्येयुर्यजमानाः यजमानाः प्रवाः वामीयेरन् मीयेरन् यत् यत्प्रतीचीनानि प्रतीचीनानि पृष्ठानि पृष्ठानि भवन्ति भवन्तीमम् इममेव एव तैः तैर्लोकम् लोकम् प्रत्यवरोहन्ति प्रत्यवरोहन्त्यथो प्रत्यवरोहन्तीति प्रति अवरोहन्ति अथो अस्मिन् अथो इत्यथो अस्मिन्नेव एव लोके लोके प्रति प्रतितिष्ठन्ति तिष्ठन्त्यनुन्मादाय अनुन्मादायेन्द्रः अनुन्मादायेत्यनुत् मादाय इन्द्रो वै वा अप्रतिष्ठितः अप्रतिष्ठित आसीत् अप्रतिष्ठित इत्यप्रतिष्ठितः आसीत् सः स प्रजापतिम् प्रजापतिमुप प्रजापतिमिति प्रजापतिम् उपाधावत् अधावत् तस्मै तस्मा एतम् एतमेकविंशतिरात्रम्। एकविंशतिरात्रमुप्र एकविंशतिरात्रमित्येकविंशतिरात्रम् प्रायच्छत् अयच्छत्तम् तमा आहरत् अहरत्तेन तेनायजत अयजत ततः ततो वै वै सः सप्रति प्रत्यतिष्ठत् अतिष्ठद्ये ये बहुयाजिनः बहुयाजिनो प्रतिष्ठिताः बहुयाजिन इति बहुयाजिनः अप्रतिष्ठिताः स्युः अप्रतिष्ठिता इत्यप्रतिष्ठिताः स्युस्ते त एकविंशतिरात्रमासीरन् एकविंशतिरात्रमित्येकविंशतिरात्रम् आसीरन् द्वादश मासाः मासाः पञ्चर्तवः ऋतवस्त्रयः त्रय इमे इमे लोकाः लोका असौ असावादित्यः आदित्य एकविंशः एकविंश एतावन्तः एकविंश इत्येकविंशः एतावन्तो वै वै देवलोकाः देवलोकास्तेषु देवलोका इति देवलोकाः तेष्वेव एव यथा पूर्वम् प्रति यथा पूर्वमिति यथा पूर्वम् प्रतितिष्ठन्ति तिष्ठन्त्यसौ असावादित्यः आदित्यो न व्यरोचत अरोचत सः स प्रजापतिम् प्रजापतिमिति प्रजापतिम् उपाधावत् अधावत्तस्मै तस्मा एतमेकविंशतिरात्रम् एकविंशतिरात्रम् एकविंशतिरात्रमित्येकविंशतिरात्रम् प्रायच्छत् अयच्छत्तम् तमा आहरत् अहरत्तेन तेनायजत अयजत ततः ततो वै वै सः सोऽरोचत अरोचत ये य एवं विद्वागुंसः एकविंशतिरात्रम् एकविंशतिरात्रमासते एकविंशतिरात्रमित्येकविंशतिरात्रम् आसते रोचन्ते रोचन्त एव एवैकविंशतिरात्रः एकविंशतिरात्रो भवति एकविंशतिरात्र इत्येकविंशतिरात्रः भवति ऋक् ऋग्वै वा एकविंशः एकविंशो ऋचम् एकविंश इत्येकविंशः ऋचमेव एव गच्छन्ति गच्छन्त्यथो अथो प्रतिष्ठाम् अथो इत्यथो प्रतिष्ठामेव प्रतिष्ठामिति प्रतिष्ठाम् एव प्रतिष्ठा प्रतिष्ठा हि प्रतिष्ठेति प्रतिष्ठा ह्येकविंशः एकविंशोऽतिरात्रः एकविंश इत्येकविंशः अतिरात्रावभितः अतिरात्रावित्यतिरात्रौ अभितो भवतः भवतो ब्रह्मवर्चसस्य परिगृहीत्यै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य परिगृहीत्या इति परिगृहीत्यैः अर्वाङ्यज्ञः यज्ञः संक्रामतु क्रामत्वमुष्मात् अमुष्मादधि अधिमाम् मामभि अभीत्यभि ऋषीणां यः यः पुरोहितः पुरोहित इति पुरहितः निर्देवं निर्वीरम् निर्देवमिति निः देवम् निर्वीरं कृत्वा निर्वीरमिति निः वीरम् कृत्वा विष्कन्धम् विष्कन्धम् तस्मिन् विष्कन्धमिति विस्कन्धम्। तस्मिन् हीयतां यः योऽस्मान् अस्मान् द्वेष्टि दिग्द्वेष्टि शरीरं यज्ञशमलं कुसीदं यज्ञशमलमिति यज्ञशमलं कुसीदं तस्मिन् सीदतु यः योऽस्मान् अस्मान् द्वेष्टि दिग्द्वेष्टि यज्ञस्य यत् तेजस्तेन संक्राम मामभि अभीत्यभि ब्राह्मणान् ऋत्विजो देवान् यज्ञस्य तपसा ते समाहम् अहमा आहुवे हुव इति हुवे इष्टेन पक्वमुप ते हुवे सवाहम् अहमित्यहम् सन्ते ते वृञ्जे सुकृतगुंसं सुकृतमिति सुकृतं सम्प्रजां पशून् प्रजामिति प्रजां पशूनिति पशून् प्रैषान् सामिधेनीः प्रैषानिति प्रएषान् सामिधेनीराघारौ सामिधेनीरिति सामिधेनीः आघारावाज्यभागौ आघारावित्याघारौ आज्यभागावाश्रुतम् आज्यभागावित्याज्यभागौ आश्रुतम् प्रत्याश्रुतम् आश्रुतमित्याश्रुतम् प्रत्याश्रुतमा प्रत्याश्रुतमिति प्रति आश्रुतम् आशृणामि शृणामि ते त इति ते प्रयाजानो याजान् सृष्टकृतम् प्रयाजानो याजानिति प्रयाजानुयाजान् सृष्टकृतमिडाम् सृष्टकृतमिति सृष्टकृतम् इडामाशिषः आशिष आशिष इत्याशिषः आवृञ्जे वृञ्जे सुवः सुवरिति सुवः अग्निनेन्द्रेण इन्द्रेण सोमेन सरस्वत्या विष्णुना देवताभिरिति देवताभिः याज्यानुवाक्याभ्यामुप याज्यानुवाक्याभ्यामिति याज्यानुवाक्याभ्याम् उपते ते हुवे सवाहम् अहं यज्ञमा आददे ददे ते वशत्कृतमिति वशते कृतम् स्तुतगुं शस्त्रम् प्रतिगरम् ग्रहम् प्रतिगरमिति प्रतिगरम् ग्रहमिडाम् इडामाशिषः आशिष आशिष इत्याशिषः आवृञ्जे वृञ्जे सुवः सुवरिति सुवः पत्नी संयाजानुप पत्नी संयाजानिति पत्नी संयाजान् उपते ते हुवे सवाहम् अहं समिष्टयजुः समिष्टयजुरा समिष्टयजुरिति समिष्टयजुः आददे ददे तव तवेति तव पशून् सुतं पुरोडाशान् सवनानि सवनान्या ओत उत यज्ञमिति यज्ञम् देवान् सेन्द्रानुप सेन्द्रानिति स इन्द्रान् उपते ते हुवे सवाहम् अहमग्निमुखान् अग्निमुखान् सोमवतः अग्निमुखानित्यग्निमुखान् सोमवतो ये सोमवत इति सोमवतः ये च विश्वे विश्व इति विश्वे भूतं भव्यं भव्यं भविष्यत् भविष्यद्वषट् वषट् स्वाहा स्वाहा नमः नम ऋक् ऋक्साम साम यजुः यजुर्वषट् वषट् स्वाहा स्वाहा नमः नमो गायत्री गायत्री त्रिष्टुप् त्रिष्टुप् जगति जगति वषट् वषट् स्वाहा स्वाहा नमः नमः पृथिवी पृथिव्यन्तरिक्षम् अन्तरिक्षं द्यौः द्यौर्वषट् वषट् स्वाहा स्वाहा नमः नमोऽग्निः अग्निर्वायुः वायुः सूर्यः सूर्यो वषट् वषट् स्वाहा स्वाहा नमः नमः प्राणः प्राणो व्यानः प्राण इति प्राणः व्यानोपानः व्यान इति वीअनः अपानो वषट् स्वाहा नमः नमोऽन्नम् अन्नं कृषिः कृषिर्वृष्टिः वृष्टिर्वषट् वषट् स्वाहा स्वाहा नमः नमः पिता पिता पुत्रः पुत्रः पौत्रः पौत्रो वषट् वषट् स्वाहा स्वाहा नमः नम इति भूर्भुवः भुवः सुवः सुवर्वषट् वषट् स्वाहा स्वाहा नमः नम इति नमः आमे मे गृहाः गृहा भवन्तु भवन्त्वा आ प्रजा प्रजा मे प्रजेति प्रजा मा आ मा यज्ञः यज्ञो विशतो विशतो वीर्यावान् वीर्यावानिति वीर्यावान् आपो देवीः देवीर्यज्ञियाः यज्ञिया मा आविशन्तु विशन्तु सहस्रस्य सहस्रस्य मा भूमा भूमा मा प्रहासीत् हासीदिति हासीत् आमे मे ग्रहः ग्रहो भवतु भवत्वा आपुरोरुक् पुरोरुक् स्तुतशस्त्रे पुरोरुगिति पुरः रुक् स्तुतशस्त्रे मा स्तुतशस्त्रे इति स्तुतशस्त्रे मा आविशतां विशतां समीची समीची इति समीची आदित्या रुद्राः रुद्रा वसवः वसवो मे मे सदस्याः सदस्याः सहस्रस्य सहस्रस्य मा भूमा भूमा मा प्रहासीत् हासीदिति हासीत् आमा माग्निष्टोमः अग्निष्टोमो विशतु अग्निष्टोम इत्यग्निस्तोमः विशतूक्थ्यः उक्थ्यश्च चादिरात्रः अतिरात्रो मा अतिरात्र इत्यतिरात्रः मा आविशतु विशत्वापि शर्वरः आपिशर्वर इत्यापि शर्वरः तिरो अह्निया मा तिरो अह्निया इति तिरः अह्नियाः मा सुहुताः सुहुता सुहुता इति सुहुताः आविशन्तु विशन्तु सहस्रस्य सहस्रस्य मा भूमा भूमा मा प्रहासीत् हासीदिति हासीत् अग्निना तपः तपोनो अन्वभवत् अभवद्वाचा वाचा ब्रह्म ब्रह्ममणिना मणिना रूपाणि रूपाणीन्द्रेण इन्द्रेण देवान् देवान् वातेन। वातेन प्राणान् प्राणान् सूर्येण प्राणानिति प्राणान् सूर्येण द्यां द्यां चन्द्रमसा चन्द्रमसा नक्षत्राणि नक्षत्राणि यमेन यमेन पितॄन् पितॄन् राज्ञा राज्ञा मनुष्यान् मनुष्यान् फलेन फलेन नादेयान् नादेयान् अजगरेण अजगरेण सर्पान् सर्पान् व्याघ्रेण व्याघ्रेणारण्यान् आरण्यान् पशून् पशून् श्येनेन श्येनेन पदत्रिणः पदत्रिणो वृष्णाः वृष्णाश्वान् अश्वान् ऋषभेण ऋषभेण गाः गावस्तेन वस्तेनाजाः अजा वृष्णिनाः वृष्णिनावीः अवीर्व्रीहिणाः व्रीहिणान्नानि अन्नानि यवेन यवेनौषधीः ओषधीर्न्यग्रोधेन न्यग्रोधेन वनस्पतीन् वनस्पतीनुदुम्बरेण उदुम्बरेणोर्जम् ऊर्जं गायत्र्या गायत्र्या छन्दागुंसि छन्दागुंसि त्रिवृता त्रिवृता स्तोमान् त्रिवृतेति त्रिवृताः स्तोमान् ब्राह्मणेन ब्राह्मणेन वाचम् वाचमिति वाचम् स्वाहाधिम् आधिमाधीताय आधिमित्याधिम् आधीताय स्वाहा आधीतायेत्याधीताय स्वाहा स्वाहा स्वाहाधीतम् आधीतं मनसे आधीतमित्याधीतं मनसे स्वाहा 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 मनः मनः प्रजापतये प्रजापतये स्वाहा प्रजापतये इति प्रजापतये स्वाहा काय काय स्वाहा स्वाहा कस्मै कस्मै स्वाहा स्वाहा कतमस्मै कतमस्मै स्वाहा स्वाहादित्यै अदित्यै स्वाहा स्वाहादित्यै अदित्यै मह्यै मह्यै स्वाहा स्वाहादित्यै अदित्यै सुमृळीकायै सुमृळीकायै स्वाहा सुमृळीकाया इति सुमृळीकायै स्वाहा सरस्वत्यै सरस्वत्यै स्वाहा स्वाहा सरस्वत्यै सरस्वत्यै बृहत्यै बृहत्यै स्वाहा स्वाहा सरस्वत्यै सरस्वत्यै पावकायै पावकायै स्वाहा स्वाहा पूष्णे पूष्णे स्वाहा स्वाहा पूष्णे पूष्णे प्रपथ्याय प्रपथ्याय स्वाहा प्रपथ्यायेति प्रपथ्याय स्वाहा पूष्णे पूष्णे नरन्धिषाय नरन्धिषाय स्वाहा स्वाहा त्वष्ट्रे त्वष्ट्रे स्वाहा स्वाहा त्वष्ट्रे त्वष्ट्रे तुरीपाय तुरीपाय स्वाहा स्वाहा त्वष्ट्रे त्वष्ट्रे पुरुरूपाय पुरुरूपाय स्वाहा पुरुरूपायेति पुरुरूपाय स्वाहा विष्णवे विष्णवे स्वाहा स्वाहा विष्णवे विष्णवे निखुर्यपाय निखुर्यपाय स्वाहा निखुर्यपायेति निखुर्यपाय स्वाहा विष्णवे विष्णवे निभूयपाय निभूयपाय स्वाहा निभूयपायेति निभूयपाय स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा दद्भ्यः स्वाहा दद्भ्यैति दद्भ्यः स्वाहा हनोभ्यां हनोभ्यां स्वाहा हनोभ्यामिति हनोभ्यां स्वाहोष्ठाभ्याम् ओष्ठाभ्यां स्वाहा स्वाहा मुखाय मुखाय स्वाहा। स्वाहा नासिकाभ्यां नासिकाभ्यां स्वाहा स्वाहा क्षीभ्यां अक्षीभ्यां स्वाहा स्वाहा कर्णाभ्यां कर्णाभ्यां स्वाहा स्वाहा पारे पार इक्षवः इक्षवो वार्येभ्यः अवार्येभ्यः पक्ष्मभ्यः पक्ष्मभ्यः स्वाहा पक्ष्मभ्य इति पक्ष्मभ्यः स्वाहा वारे अवार इक्षवः इक्षवः पार्येभ्यः पार्येभ्यः पक्ष्मभ्यः पक्ष्मभ्यः स्वाहा पक्ष्मभ्य इति पक्ष्मभ्यः स्वाहा शीर्ष्णे शीर्ष्णे स्वाहा स्वाहा भ्रूभ्यां भ्रूभ्यां स्वाहा स्वाहा ललाटाय ललाटाय स्वाहा स्वाहा मूर्ध्ने मूर्ध्ने स्वाहा स्वाहा मस्तिष्काय मस्तिष्काय स्वाहा स्वाहा केशेभ्यः केशेभ्यः स्वाहा स्वाहा वहाय वहाय स्वाहा स्वाहा ग्रीवाभ्यः ग्रीवाभ्यः स्वाहा स्वाहा स्कन्धेभ्यः स्कन्धेभ्यः स्वाहा स्वाहा कीकसाभ्यः कीकसाभ्यः स्वाहा स्वाहा पृष्टीभ्यः पृष्टीभ्यः स्वाहा पृष्टीभ्य इति पृष्टीभ्यः स्वाहा पादस्याय पादस्याय स्वाहा स्वाहा पार्श्वाभ्यां पार्श्वाभ्यां स्वाहा स्वाहा गुंसाभ्याम् अगुंसाभ्यां स्वाहा स्वाहा दोषभ्यां दोषभ्यां स्वाहा दोषभ्यामिति दोषाभ्यां स्वाहा बाहुभ्यां बाहुभ्यां स्वाहा बाहुभ्यामिति बाहुभ्यां स्वाहा जङ्घाभ्यां जङ्घाभ्यां स्वाहा स्वाहा श्रोणीभ्यां श्रोणीभ्यां स्वाहा श्रोणीभ्यामिति श्रोणीभ्यां स्वाहोरुभ्याम् ऊरुभ्यां स्वाहा ऊरुभ्यामित्यूरुभ्यां स्वाहा अष्ठीवद्भ्याम् अष्ठीवद्भ्यां स्वाहा अष्ठीवद्भ्यामित्यष्ठीवद्भ्यां स्वाहा जङ्घाभ्यां जङ्घाभ्यां स्वाहा स्वाहा भसते भसते स्वाहा स्वाहा शिखण्डेभ्यः शिखण्डेभ्यः स्वाहा स्वाहा बालधानाय बालधानाय स्वाहा बालधानायेति बालधानाय स्वाहाण्डाभ्याम् आण्डाभ्यां स्वाहा स्वाहा शेपाय शेपाय स्वाहा स्वाहा रेतसे रेतसे स्वाहा स्वाहा प्रजाभ्यः प्रजाभ्यः स्वाहा प्रजाभ्य इति प्रजाभ्यः स्वाहा प्रजननाय प्रजननाय स्वाहा प्रजननायेति प्रजननाय स्वाहा पद्भ्यः पद्भ्यः स्वाहा पद्भ्य इति पदेभ्यः स्वाहा शफेभ्यः शफेभ्यः स्वाहा स्वाहा लोमभ्यः लोमभ्यः स्वाहा लोमभ्य इति लोमभ्यः स्वाहा त्वचे त्वचे स्वाहा स्वाहा लोहिताय लोहिताय स्वाहा स्वाहा मागुंसाय मागुंसाय स्वाहा स्वाहा स्रावभ्यः स्रावभ्यः स्वाहा स्रावभ्य इति स्रावभ्यः स्वाहा स्थभ्यः अस्थभ्यः स्वाहा अस्थभ्य इत्यस्थभ्यः स्वाहा मज्जभ्यः मज्जभ्यः स्वाहा मज्जभ्य इति मज्जभ्यः स्वाहाङ्गेभ्यः अङ्गेभ्यः स्वाहा स्वाहात्मने आत्मने स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा अञ्जेताय स्वाहा अञ्जेतायेत्यञ्जी एताय स्वाहाञ्जिसक्थाय अञ्जिसक्थाय स्वाहा। अञ्जिसक्थायेत्यञ्जि सक्थाय स्वाहा शितिपदे स्वाहा शितिपद इति शितिपदे स्वाहा शितिककुते स्वाहा शितिककुत इति शितिककुते स्वाहा शितिरन्ध्राय स्वाहा शितिरन्ध्रायेति शितिरन्ध्राय स्वाहा शितिपृष्ठाय स्वाहा शितिपृष्ठायेति शितिपृष्ठाय स्वाहा शित्यगुंसाय स्वाहा शित्यगुंसायेति शिति अगुंसाय स्वाहा पुष्पकर्णाय स्वाहा पुष्पकर्णायेति पुष्पकर्णाय स्वाहा शित्योष्ठाय स्वाहा शित्योष्ठायेति शिति ओष्ठाय स्वाहा शितिभ्रवे स्वाहा शितिभ्रव इति शितिभ्रवे स्वाहा शितिभसदे स्वाहा शितिभसद इति शितिभसदे स्वाहा श्वेतानुकाशाय स्वाहा श्वेतानुकाशायेति श्वेत अनुकाशाय स्वाहा अञ्जये स्वाहा स्वाहा ललामाय स्वाहा स्वाहा असितज्ञवे स्वाहा असितज्ञव इत्यसितज्ञवे स्वाहा कृष्णैताय स्वाहा कृष्णैतायेति कृष्ण एताय स्वाहा रोहितैताय स्वाहा रोहितैतायेति रोहित एताय स्वाहा अरुणैताय स्वाहा अरुणैतायेत्यरुण एताय स्वाहेदृशाय ईदृशाय स्वाहा स्वाहा कीदृशाय स्वाहा स्वाहा तादृशाय स्वाहा स्वाहा सदृशाय स्वाहा स्वाहा विसदृशाय स्वाहा विसदृशायेति विसदृशाय स्वाहा सुसदृशाय स्वाहा सुसदृशायेति सुसदृशाय स्वाहा रूपाय स्वाहा स्वाहा सर्वस्मै स्वाहा स्वाहेति स्वाहा कृष्णाय स्वाहा स्वाहा श्वेताय स्वाहा स्वाहा पिशङ्गाय स्वाहा स्वाहा सारङ्गाय स्वाहा स्वाहा अरुणाय स्वाहा स्वाहा गौराय स्वाहा स्वाहा बभ्रवे स्वाहा स्वाहा नकुलाय स्वाहा स्वाहा रोहिताय स्वाहा स्वाहा शोणाय स्वाहा स्वाहा श्यावाय स्वाहा स्वाहा श्यामाय स्वाहा स्वाहा पाकलाय स्वाहा स्वाहा स्वरूपाय स्वाहा स्वरूपायेति स्वरूपाय स्वाहा अनुरूपाय स्वाहा अनुरूपायेत्यनुरूपाय स्वाहा विरूपाय स्वाहा विरूपायेति विरूपाय स्वाहा स्वरूपाय स्वाहा स्वरूपायेति सरूपाय स्वाहा प्रतिरूपाय स्वाहा प्रतिरूपायेति प्रतिरूपाय स्वाहा शबलाय स्वाहा स्वाहा कमलाय स्वाहा स्वाहा कृष्णये स्वाहा स्वाहा पृश्निसक्थाय स्वाहा पृश्निसक्थायेति पृश्निसक्थाय स्वाहा सर्वस्मै स्वाहा स्वाहेति स्वाहा ओषधीभ्यः स्वाहा ओषधीभ्यः स्वाहा मूलेभ्यः स्वाहा स्वाहा तूलेभ्यः स्वाहा स्वाहा काण्डेभ्यः स्वाहा स्वाहा वलिषेभ्यः स्वाहा स्वाहा पुष्पेभ्यः। पुष्पेभ्यः स्वाहा स्वाहा फलेभ्यः फलेभ्यः स्वाहा स्वाहा गृहीतेभ्यः गृहीतेभ्यः स्वाहा स्वाहा गृहीतेभ्यः अगृहीतेभ्यः स्वाहा स्वाहा अवपन्नेभ्यः अवपन्नेभ्यः स्वाहा अवपन्नेभ्य इत्यवपन्नेभ्यः स्वाहा शयानेभ्यः शयानेभ्यः स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा वनस्पतिभ्यः स्वाहा वनस्पतिभ्य इति वनस्पतिभ्यः स्वाहा मूलेभ्यः मूलेभ्यः स्वाहा स्वाहा तूलेभ्यः तूलेभ्यः स्वाहा स्वाहा स्कन्धोभ्यः स्कन्धोभ्यः स्वाहा स्कन्धोभ्य इति स्कन्धाभ्यः स्वाहा शाखाभ्यः शाखाभ्यः स्वाहा स्वाहा पर्णेभ्यः पर्णेभ्यः स्वाहा स्वाहा पुष्पेभ्यः पुष्पेभ्यः स्वाहा स्वाहा फलेभ्यः फलेभ्यः स्वाहा स्वाहा गृहीतेभ्यः गृहीतेभ्यः स्वाहा स्वाहा गृहीतेभ्यः अगृहीतेभ्यः स्वाहा स्वाहा अवपन्नेभ्यः अवपन्नेभ्यः स्वाहा अवपन्नेभ्य इत्यवपन्नेभ्यः स्वाहा शयानेभ्यः शयानेभ्यः स्वाहा स्वाहा शिष्टाय शिष्टाय स्वाहा स्वाहातिशिष्टाय अतिशिष्टाय स्वाहा अतिशिष्टायेत्यतिशिष्टाय स्वाहा परिशिष्टाय परिशिष्टाय स्वाहा परिशिष्टायेति परिशिष्टाय स्वाहा संशिष्टाय संशिष्टाय स्वाहा संशिष्टायेति संशिष्टाय स्वाहोच्छिष्टाय उच्छिष्टाय स्वाहा उच्छिष्टायेत्युच्छिष्टाय स्वाहा रिक्ताय रिक्ताय स्वाहा स्वाहा रिक्ताय अरिक्ताय स्वाहा स्वाहा प्ररिक्ताय प्ररिक्ताय स्वाहा प्ररिक्तायेति प्ररिक्ताय स्वाहा सगुंरिक्ताय सगुंरिक्ताय स्वाहा सगुंरिक्तायेति संरिक्ताय स्वाहोद्रिक्ताय उद्रिक्ताय स्वाहा उद्रिक्तायेत्युद्रिक्ताय स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा बृहस्पतिर्कामयत कामयत श्रत् षण्मे मे देवाः देवादधीरन् दधीरन् गच्छेयम् गच्छेयम् पुरोधाम् पुरोधामिति पुरोधामिति पुरः धाम् इति सः स एतम् एतम् चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमपश्यत् चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् अपश्यत्तम् तमा आहरत् अहरत्तेन तेनायजत अयजत ततः ततो वै वै तस्मै तस्मै श्रद् श्रद्देवाः देवा अदधत अदधत अगच्छत् अगच्छत् पुरोधाम् पुरोधाम् ये पुरोधामिति पुरः धाम् य एवम् एवम् विद्वागुंसः विद्वागुंसश्चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमासते चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् आसते श्रद् श्रदेभ्यः एभ्यो मनुष्याः मनुष्या दधते दधते गच्छन्ति गच्छन्ति पुरोधाम् पुरोधाम् ज्योतिः पुरोधामिति पुरः धाम् ज्योतिर्गौः गौरायुः आयुरिति इति त्र्यः त्र्यः भवन्ति त्र्यः इति त्रिअहाः भवन्तीयम् इयं वाव वाव ज्योतिः ज्योतिरन्तरिक्षम् अन्तरिक्षं गौः गौरसौ असा वायुः आयुरिमान् इमानेव एव लोकान् लोकानभ्यारोहन्ति अभ्यारोहन्त्यभिपूर्वम् अभ्यारोहन्तीत्यभि आरोहन्ति अभिपूर्वम् त्र्यहाः अभिपूर्वमित्यभिपूर्वम् त्र्यः भवन्ति त्र्यः इति त्रिअहाः भवन्त्यभिपूर्वम् अभिपूर्वमेव अभिपूर्वमित्यभिपूर्वम्। एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमभ्यारोहन्ति अभ्यारोहन्ति सत्रम् अभ्यारोहन्तीत्यभि आरोहन्ति असत्रम् वै वा एतत् एतद्यत् यदछन्दोमम् अच्छन्दोमं यत् अच्छन्दोममित्यछन्दः माम् यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दः माः भवन्ति तेन तेन सत्रम् सत्रम् देवताः देवता एव एव पृष्ठैः पृष्ठैरव अवरुन्धते रुन्धते पशून् पशून् छन्दोमैः छन्दोमैरोजः छन्दोमैरिति छन्दःमैः ओजो वै वै वीर्यम् वीर्यम् पृष्ठानि पृष्ठानि पशवः पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दः माः ओजस्येव एव वीर्ये वीर्ये पशुषु पशुषु प्रति प्रतितिष्ठन्ति तिष्ठन्ति बृहद्रसन्धराभ्याम् बृहद्रसन्धराभ्यां यन्ति बृहद्रसन्धराभ्यामिति बृहद् रसन्धराभ्याम् यन्तीयम् इयं वाव वावरसन्धरम् रसन्धरमसौ रसन्धरमिति रसन्तरम् असौ बृहद् बृहदाभ्याम् आभ्यामेव एव यन्ति यन्त्यथो अथो अनयोः अथो इत्यथो अनयोरेव एव प्रति प्रतितिष्ठन्ति तिष्ठन्त्येते एते वै एते इत्येते वै यज्ञस्य यज्ञस्यान्यसायनी अन्यसायनी श्रुती अन्यसायनी इत्यन्यसा अयनी श्रुतीताभ्याम् श्रुती इति श्रुती ताभ्यामेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकयन्ति यन्ति चतुर्विंशतिरात्रः चतुर्विंशतिरात्रो भवति चतुर्विंशतिरात्र इति चतुर्विंशतिरात्रः भवति चतुर्विंशतिः चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुः विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः संवत्सरः संवत्सर इति संवत्सरः संवत्सरः सुवर्गः संवत्सर इति संवत्सरः स्वर्गो लोकः सुवर्ग इति सुवहागः लोकः संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव सुवर्गे स्वर्गे लोके स्वर्ग इति सुवहागे लोके प्रति प्रतितिष्ठन्ति तिष्ठन्त्यथो अथो चतुर्विंशत्यक्षरा अथो इत्यथो चतुर्विंशत्यक्षरा गायत्री चतुर्विंशत्यक्षरे चतुर्विंशति अक्षराः गायत्री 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 ब्रह्मवर्चसम् ब्रह्मवर्चसम् गायत्र्या ब्रह्मवर्चसमिति ब्रह्मवर्चसम् गायत्र्यैव एव ब्रह्मवर्चसम् ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवरुन्धते रुन्धते अतिरात्रौ अतिरात्रावभितः अतिरात्रावित्यपि रात्रौ अभितो भवतः भवतो ब्रह्मवर्चसस्य ब्रह्मवर्चसस्य परिगृहीत्यै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य परिगृहीत्या इति परिगृहीत्यै वै मनुष्याः मनुष्या एवं एवं देवाः देवा अग्रे अग्रासन् आसन्ते ते कामयन्त अकामयन्तावर्तिम् अवर्तिम् पाप्मानम् पाप्मानं मृत्युम् मृत्युमपहत्य अपहत्य दैवीम् अपहत्येत्यपहत्य दैवीगुं सगुंसदम् सगुंसदम् गच्छेम सगुंसदमिति सांसदम् गच्छेमेति इति ते त एतम् एतम् चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमपश्यन् चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् अपश्यन्तम्। तमा आहरन् अहरन्तेन तेनायजन्त अयजन्त ततः ततो वै वै ते वर्तिम् अवर्तिं पाप्मानं पाप्मानं मृत्युमपहत्य अपहत्य दैवीम् अपहत्येत्यपहत्य दैवीकं सगुंसदम् सगुंसदमगच्छन् सगुंसदमिति सांसदम् अगच्छन् ये य एवं विद्वागुंसश्चतुर्विंशतिरात्रमासते चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् आसते वर्तिम् अवर्तिमेव एव पाप्मानम् पाप्मानमपहत्य अपहत्य श्रियम् अपहत्येत्यपहत्य श्रियं गच्छन्ति गच्छन्ति श्रीः श्रीर्हि हि मनुष्यस्य मनुष्यस्य दैवी दैवी सगुंसत् सगुंसज्ज्योतिः सगुंसदिति संसत् ज्योतिरतिरात्रः अतिरात्रो भवति अतिरात्र इत्यतिरात्रः भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्य लोकस्यानुख्यात्यै अनुख्यात्यै पृष्ठ्यः अनुख्यात्या इत्यनुख्यात्यै पृष्ठ्यः षडः षडहो भवति षडः इति षड् अहः भवति षड् षड्वै वा ऋतवः ऋतवः संवत्सरः संवत्सरस्तं संवत्सर इति संवत्सरः तं मासाः मासा अर्धमासाः अर्धमासा ऋतवः अर्धमासा इत्यर्धमासाः ऋतवः प्रविश्य प्रविश्य दैवीं प्रविश्येति प्रविश्य दैवीकं सगुंसदम् सगुंसदमगच्छन् सगुंसदमिति सांसदम् अगच्छन् ये एवं विद्वागुंसः विद्वागुंसश्चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमासते चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् आसते संवत्सरम् संवत्सरमेव संवत्सरमिति संवत्सरम् एव प्रविश्य प्रविश्य पश्यसि प्रविश्येति प्रविश्य पश्यसीकं सगुंसदम् सगुंसदं गच्छन्ति सगुंसदमिति सांसदम् गच्छन्ति त्रयः त्रयस्त्रयस्त्रिपुंसाः त्रयस्त्रिपुंसा अवस्थात् त्रयस्त्रिपुंसा इति त्रयः त्रिपुंसाः अवस्थात् भवन्ति भवन्ति त्रयः त्रयस्त्रयस्त्रिपुंसाः त्रयस्त्रिपुंसाः परस्तात् त्रयस्त्रिपुंसा इति त्रयः त्रिपुंसाः परस्तात् त्रयस्त्रिपुंसैः त्रयस्त्रिपुंसैरेव त्रयस्त्रिपुंसैरिति त्रयः त्रिपुंसैः एवोभयतः उभयतो वर्तिम् अवर्तिं पाप्मानम् पाप्मानमपहत्य अपहत्य दैवीम् अपहत्येत्यपहत्य दैवीकं सगुंसदम् सगुंसदम् मध्यतः सगुंसदमिति सांसदम् मध्यतो गच्छन्ति। हरिः ॐ। श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ॐ।